श्रीमन्नारायणीयं दशकं 14 कपिल अवतारः कपिलर् अवतारम्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्म निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखं निनाय समये खलु तत्र कर्दमाख्यो द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समाशिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलि सरोजपाणिपद्मं हसितोल्लसिताननं विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्ट समगात् कर्दममागति प्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिर्वृतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादं स पुनस्त्वदुपासनप्रभावाद् दयिता कामकृते कृते विमाने वनिता कुलसङ्कुलो नवात्मा व्यकरद्देवपतेषु देवहूत्या शतवर्षमतव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयान समुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुकोऽन्यवासीत् निजभर्तृगिरा भवन्निषेवा निरतायामत देवदेवहूत्यां कपिलस्त्वमजायता जनानां प्रतयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौगात्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।